गौरीशङ्करं देवदेवं त्रिलोकेशं महेश्वरं वन्देऽहं पार्वतीनाथं भक्तानुग्रहकारकम्। नमः शिवाय शान्ताय नमः पार्वत्यै नमो नमः। उमामहेश्वरं वन्दे सर्वसिद्धिप्रदायकम्। कैलासवासिनं देवं गौरीसहितमव्ययम्। त्रिनेत्रं चन्द्रशेखरं वन्दे भक्तार्तिनाशनम्। गौरीवामाङ्गसंयुक्तं नीलकण्ठं दयापरं भुक्तिमुक्तिप्रदातारं वन्दे शङ्करपार्वती। अर्धनारीश्वरं दिव्यं जगत्सृष्टिस्थितिप्रदं शिवशक्त्यात्मकं नित्यं वन्देऽहं परमेश्वरम्। भवभीतिहरं देवं सौम्यरूपं कृपानिधिं गौरीशङ्करमाश्रित्य लभते परमं सुखम्। गङ्गाधरं शूलधरं वृषभध्वजमव्ययम्। गौरीपतिं महादेवं वन्दे भक्तार्थसिद्धये। उमाकान्तं जगन्नाथं शङ्करं लोकनायकं भवबन्धविनाशाय वन्दे भक्तजनाश्रयम्। शशाङ्कशेखरं देवं नागाभरणभूषितं गौरीशङ्करमाद्यन्तं नमामि करुणानिधिम्। दिगम्बरं विश्वनाथं शूलपाणिं कृपाकरम् उमासहितमीडेऽहं सर्वाभीष्टफलप्रदम्। वामदेवं महादेवं सर्वलोकैककारणं गौरीशङ्करमाद्यन्तं वन्दे भक्तवत्सलम्। कालकालं कृपालुं तं नीलकण्ठं
सर्वसौख्यप्रदायकम् गौरीशङ्करं देवदेवं त्रिलोकेशं महेश्वरम् वन्देऽहं पार्वतीनाथं भक्तानुग्रहकारकम् नमः शिवाय शान्ताय नमः पार्वते नमो नमः उमा महेश्वरं वन्दे सर्वसिद्धिप्रदायकम् कैलासवासिनं देवं गौरीसहितमव्ययम् त्रिनेत्रं चन्द्रशेखरं वन्दे भक्तार्तिनाशनम् गौरीवामाङ्गसंयुक्तं नीलकण्ठं दयापरम् भुक्तिमुक्तिप्रदातारं वन्दे शङ्करपार्वती अर्धनारीश्वरं दिव्यं जगत्सृष्टिस्थितिप्रदम् शिवशक्त्यात्मकं नित्यं वन्देऽहं परमेश्वरम् भवभीतिहरं देवं सौम्यरूपं कृपानिधिं गौरीशङ्करमाश्रित्य लभते परमं सुखम् गङ्गाधरं शूलधरं वृषभध्वजमव्ययम् गौरीपतिं महादेवं वन्दे भक्तार्थसिद्धये उमाकान्तं जगन्नाथं शङ्करं लोकनायकं भवबन्धविनाशाय वन्दे भक्तजनाश्रयम् शशाङ्कशेखरं देवं नागाभरणभूषितं गौरीशङ्करमाद्यन्तं नमामि करुणानिधिम् दिगम्बरं विश्वनाथं शूलपाणिं कृपाकरम् उमा
हृदयस्थितम् गौरीशङ्करमीडेहं मोक्षमार्गप्रदायकम् आनन्दमूर्तिं देवेशं पार्वतीसहितं प्रभुं वन्दे गौरीशङ्करं तं सर्वसौख्यप्रदायकम् गौरीशङ्करं देवदेवं त्रिलोकेशं महेश्वरम् वन्देऽहं पार्वतीनाथं भक्तानुग्रहकारकम् नमः शिवाय शान्ताय नमः पार्वते नमो नमः उमामहेश्वरं वन्दे सर्वसिद्धिप्रदायकम् कैलासवासिनं देवं गौरीसहितमव्ययम् त्रिनेत्रं चन्द्रशेखरं वन्दे भक्तार्तिनाशनम् गौरीवामाङ्गसंयुक्तं नीलकण्ठं दयापरम् भुक्तिमुक्तिप्रदातारं वन्दे शङ्करपार्वती अर्धनारीश्वरं दिव्यं जगत्सृष्टिस्थितिप्रदम् शिवशक्त्यात्मकं नित्यं वन्देऽहं परमेश्वरम् भवभीतिहरं देवं सौम्यरूपं कृपानिधिं गौरीशङ्करमाश्रित्य लभते परमं सुखम् गङ्गाधरं शूलधरं वृषभध्वजमव्ययम् गौरीपतिं महादेवं वन्दे भक्तार्थसिद्धये उमाकान्तं जगन्नाथं शङ्करं लोकनायकं भवबन्धविनाशाय वन्दे भक्तजनाश्रयम् शशाङ्कशेखरं देवं नागाभरणभूषितं गौरीशङ्करमाद्यन्तं नमामि करुणानिधिम् दिगम्बरं विश्वनाथं शूलपाणिं कृपाकरम् उमासहितमीडेहं सर्वाभीष्टफलप्रदम् वामदेवं महादेवं सर्वलोकैककारणम् गौरीशङ्करमाद्यन्तं वन्दे भक्तवत्सलम् कालकालं कृपालुं तं नीलकण्ठं दयानिधिम् उमापतिं नमस्यामि सर्वदुःखनिवारणम् रुद्रं पशुपतिं देवं सर्वभूतहिते रतं गौरीशङ्करमीडेऽहं भक्तानां सुखदायकम् विश्वेश्वरं
विश्वरूपं विश्वाधारं सनातनम् उमामहेश्वरं वन्दे सर्वकामफलप्रदम् नित्यं ध्यानपरं शान्तं योगिनां हृदयस्थितम् गौरीशङ्करमीडेहं मोक्षमार्गप्रदायकम् आनन्दमूर्तिं देवेशं पार्वतीसहितं प्रभुं वन्दे गौरीशङ्करं तं सर्वसौख्यप्रदायकम् गौरीशङ्करं देवदेवं त्रिलोकेशं महेश्वरम् वन्देऽहं पार्वतीनाथं भक्तानुग्रहकारकम् नमः शिवाय शान्ताय नमः पार्वते नमो नमः उमामहेश्वरं वन्दे सर्वसिद्धिप्रदायकम् कैलासवासिनं देवं गौरीसहितमव्ययम् त्रिनेत्रं चन्द्रशेखरं वन्दे भक्तार्तिनाशनम् गौरीवामाङ्गसंयुक्तं नीलकण्ठं दयापरम् भुक्तिमुक्तिप्रदातारं वन्दे शङ्करपार्वती अर्धनारीश्वरं दिव्यं जगत्सृष्टिस्थितिप्रदम् शिवशक्त्यात्मकं नित्यं वन्देऽहं परमेश्वरम् भवभीतिहरं देवं सौम्यरूपं कृपानिधिं गौरीशङ्करमाश्रित्य लभते परमं सुखम् गङ्गाधरं शूलधरं वृषभध्वजमव्ययम् गौरीपतिं महादेवं वन्दे भक्तार्थसिद्धये उमाकान्तं जगन्नाथं शङ्करं लोकनायकं भवबन्धविनाशाय वन्दे भक्तजनाश्रयम् शशाङ्कशेखरं देवं नागाभरणभूषितं गौरीशङ्करमाद्यन्तं नमामि करुणानिधिम् दिगम्बरं विश्वनाथं शूलपाणिं कृपाकरम् उमासहितमीडेऽहं सर्वाभीष्ट
वन्देऽहं पार्वतीनाथं भक्तानुग्रहकारकम् नमः शिवाय शान्ताय नमः पार्वते नमो नमः उमामहेश्वरं वन्दे सर्वसिद्धिप्रदायकम् कैलासवासिनं देवं गौरीसहितमव्ययम् त्रिनेत्रं चन्द्रशेखरं वन्दे भक्तार्तिनाशनम् गौरीवामाङ्गसंयुक्तं नीलकण्ठं दयापरम् भुक्तिमुक्तिप्रदातारं वन्दे शङ्करपार्वती अर्धनारीश्वरं दिव्यं जगत्सृष्टिस्थितिप्रदम् शिवशक्त्यात्मकं नित्यं वन्देऽहं परमेश्वरम् भवभीतिहरं देवं सौम्यरूपं कृपानिधिं गौरीशङ्करमाश्रित्य लभते परमं सुखम् गङ्गाधरं शूलधरं वृषभध्वजमव्ययम् गौरीपतिं महादेवं वन्दे भक्तार्थसिद्धये उमाकान्तं जगन्नाथं शङ्करं लोकनायकं भवबन्धविनाशाय वन्दे भक्तजनाश्रयम् शशाङ्कशेखरं देवं नागाभरणभूषितं गौरीशङ्करमाद्यन्तं नमामि करुणानिधिम् दिगम्बरं विश्वनाथं शूलपाणिं कृपाकरम् उमासहितमीडेऽहं सर्वाभीष्टफलप्रदम् वामदेवं महादेवं सर्वलोकैककारणम् गौरीशङ्करमाद्यन्तं वन्दे भक्तवत्सलम् कालकालं कृपालुं तं नीलकण्ठं दयानिधिम् उमापतिं नमस्यामि सर्वदुःखनिवारणम् रुद्रं पशुपतिं देवं सर्वभूतहिते रतं गौरीशङ्करमीडेऽहं भक्तानां सुखदायकम् विश्वेश्वरं विश्वरूपं विश्वाधारं सनातनम् उमामहेश्वरं वन्दे सर्वकामफलप्रदम् नित्यं ध्यानपरं शान्तं योगिनां हृदयस्थितं गौरीशङ्करमीडेऽहं मोक्षमार्गप्रदायकम्
सर्वसिद्धिप्रदायकम् कैलासवासिनं देवं गौरीसहितमव्ययम् त्रिनेत्रं चन्द्रशेखरं वन्दे भक्तार्तिनाशनम् गौरीवामाङ्गसंयुक्तं नीलकण्ठं दयापरम् भुक्तिमुक्तिप्रदातारं वन्दे शङ्करपार्वती अर्धनारीश्वरं दिव्यं जगत्सृष्टिस्थितिप्रदम् शिवशक्त्यात्मकं नित्यं वन्देऽहं परमेश्वरम् भवभीतिहरं देवं सौम्यरूपं कृपानिधिं गौरीशङ्करमाश्रित्य लभते परमं सुखम् गङ्गाधरं शूलधरं वृषभध्वजमव्ययम् गौरीपतिं महादेवं वन्दे भक्तार्थसिद्धये उमाकान्तं जगन्नाथं शङ्करं लोकनायकं भवबन्धविनाशाय वन्दे भक्तजनाश्रयम् शशाङ्कशेखरं देवं नागाभरणभूषितं गौरीशङ्करमाद्यन्तं नमामि करुणानिधिम् दिगम्बरं विश्वनाथं शूलपाणिं कृपाकरम् उमासहितमीडेऽहं सर्वाभीष्टफलप्रदम् वामदेवं महादेवं सर्वलोकैककारणम् गौरीशङ्करमाद्यन्तं वन्दे भक्तवत्सलम् कालकालं कृपालुं तं नीलकण्ठं दयानिधिम् उमापतिं नमस्यामि सर्वदुःखनिवारणम् रुद्रं पशुपतिं देवं सर्वभूतहिते रतं गौरीशङ्करमीडेऽहं भक्तानां सुखदायकम् विश्वेश्वरं विश्वरूपं विश्वाधारं सनातनम् उमामहेश्वरं वन्दे सर्वकामफलप्रदम् नित्यं ध्यानपरं शान्तं योगिनां हृदयस्थितम् गौरीशङ्करमीडेऽहं मोक्षमार्गप्रदायकम् आनन्दमूर्तिं देवेशं पार्वतीसहितं प्रभुं वन्दे गौरीशङ्करं तं सर्वसौख्यप्रदायकम् गौरीशङ्करं देवं
व्यवसित